So take a moment and prepare yourself for our invocation. We will collectively recite the Saubhagya Hridaya Stotra of Shivananda Yogi. Let's chant. तन्महः परमं नौमि कृत्यैः पञ्चभिरङ्कितम् अशेषविश्वभेदात्मा पूर्णाहन्तात्मकं शिवम् त्रिधा विभक्तं यद्वस्तु स्तोत्रे स्तुत्यस्तुतिक्रमात् एकस्मै महसे तस्मै नमः सकलचक्षुषे स्मरामि तां परां वाचं पश्यन्त्यादिक्रमाश्रया नानाविधरसाकार महानुभवरूपिणी देशकालपदार्थात्मा यद्यद्वस्तु यथा यथा तत्तद्रूपेण या भाति तां श्रये संविधिं कलाम् मूलादिबिलपर्यन्तं महात्रिपुरसुन्दरी या तनुस्ते तडित्प्रख्या तां भजे भवशातनी यो नौ कनकपुञ्जाभं हृदि विद्युच्छटोज्ज्वलम् आज्ञायां चन्द्रसङ्काशम् महस्तव महेश्वरी प्रसृतामृतरश्म्यौघा सन्दर्पितचराचरां भवानि भवशान्त्यै त्वां भावयाम्यमृतेश्वरी वर्णकलापदं तत्त्वं मन्त्रो भुवनमेव च इत्यद्भषट्कं देवेशी भाति त्वयि चिदात्मनि अनाश्रितादिकालाग्नि रुद्रान्तं चित्रमद्भुतम् उन्मीलयसि मातस्त्वं प्रकाशवपुषि त्वयि यदिदं भासते देवी नामरूपक्रियात्मकं प्रकाशवपुषि तत्सर्वं नातिरिच्यते नेत्रादिजालकोपान्ते हृत्पद्मासनलीलया वारं वारं त्वया देवी रूपादिमधुसेव्यते संविद्देव्यसमाक्रम्य विषयानमृतासवान् योगिनां प्रेषयन्त्यार्ये त्वत्पूजार्थं हि सर्वदा
सकलकामदम् इति विरचितम् एतत् त्रयीपुरं स्तोत्रमाप्तम् प्रकटितपरमार्थम् योगिवर्योपजुष्टम् ध्वंसनानन्यकार्यम् प्रतीयजनविधानम् सेव्यतां भक्तियुक्तैः सेव्यतां भक्तियुक्तैः